लम्बोदरस्य विकट विघ्ननाश विनायक धूम्रकेतु गुणार्दाखे भालचन्द्र गजानन द्वादशैतानि नामानि य पठेत् नयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतस्य न जायते। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम पवित्रं पवित्रं वा सर्वं वश्चागतोऽपि वा यस्मरे पुण्डरीकाक्षो सबाह्याभ्यन्तरशुचि यस्मरेत पुण्डरीकाक्षो सबाह्याभ्यन्तरशुचि पापं पापकर्माहं पापात्मा पापसम्भवो त्राहि मां पुण्डरीकाक्षो सर्वपाप हरे हरे सर्वक्लेश हरे हरे सर्वं दुःख हरे हरे।